षष्ठीदेवी स्तोत्रम्। प्रियव्रत उवाच। नमो देवै महादेवै सिद्ध्यै शान्त्यै नमो नमः। शुभायै देवसेनायै षष्ठीदेवै नमो नमः। वरदायै पुत्रदायै धनदायै नमो नमः। सुखदायै मोक्षदायै षष्ठीदेवै नमो नमः। शक्ते षष्ठांशरूपायै सिद्धायै च नमो नमः। मायायै सिद्धयोगिन्यै षष्ठीदेवै नमो नमः। पारायै पारदायै च षष्ठीदेवै नमो नमः। सारायै सारदायै च पारायै सर्वकर्मणां। बालाधिष्ठातृदेवै च षष्ठीदेवै नमो नमः। कल्याणदायै कल्याणै फलदायै च कर्मणां। प्रत्यक्षायै च भक्तानां षष्ठीदेवै नमो नमः। पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु देवरक्षणकारिण्यै षष्ठीदेवै नमो नमः। शुद्धसत्त्वस्वरूपायै वन्दितायै नृणां सदा। हिंसाक्रोधैर्वर्जितायै षष्ठीदेवै नमो नमः। धनं देहि प्रियां देहि पुत्रं देहि सुरेश्वरी। धर्मं देहि यशो देहि षष्ठीदेवै नमो नमः। भूमिं देहि प्रजां देहि देहि विद्यां सुपूजिते। कल्याणं च जयं देहि षष्ठीदेवै नमो नमः। इति देवीं च संस्तूय लेभे पुत्रं प्रियव्रतः। यशस्विनं च राजेन्द्रं षष्ठीदेवी प्रसादतः। षष्ठीस्तोत्रमिदं ब्रह्मन् यः शृणोति च वत्सरम्। अपुत्रो लभते पुत्रं वरं सुचिरजीवनम्। वर्षमेकं च या भक्त्या संयतेदं शृणोति च सर्वपापाद्विनिर्मुक्ता महावन्द्या प्रसूयते। वीरपुत्रं च गुणिनं विद्यावन्तं यशस्विनं सुचिरायुष्मन्तमेव षष्ठीमातृप्रसादतः। इति श्रीब्रह्मवैवर्तपुराणे श्रीप्रियव्रतरचितं षष्ठीदेवी स्तोत्रं सम्पूर्णम्।